नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। सर्वेभ्यो नमो नमः। मम नाम डी मधुस्मिता आचार्य। अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्री सदाशिवपरिसरे शिक्षाशास्त्रे प्रथमवर्षे पठामि। मम अनुक्रमाङ्कः भवति 3 एवं च मम मार्गदर्शिकायाः नाम भवति डॉक्टर मो गोस्वामी महोदयाः। अद्य अहं मूल्याङ्कन उपकरणानां विषये किञ्चित् वक्तुम् इच्छामि। वयं यदा कक्षायां मूल्याङ्कनं कुर्मः एवं च कस्यचित् व्यक्तिविशेषस्य मूल्याङ्कनं कुर्मः तदानीं वयं मूल्याङ्कनस्य उपकरणानां साहाय्येन एव मूल्याङ्कनं कुर्मः। अतः अहम् इदानीं मूल्याङ्कन उपकरणानां विषये यथामति वदामि। प्रथमतः मूल्याङ्कनस्य साधनानां विषये वयं चर्चां कुर्मः। मूल्याङ्कनसाधनानां मध्ये आयाति प्रथमं भवति परीक्षणम्। अस्य मुख्य उद्देश्यं भवति वैयक्तिकविभिन्नतायाः मूल्याङ्कनं, यथा तथ्यानां वा घटकानां परिवर्तनं, तस्य व्यवहारस्य निष्पादनम् एवं च भाविजीवने तस्य कथं प्रयोगः भवति तस्य परीक्षणं भवति। ततः परमायाति अवलोकनविधिः। अवलोकनविधिः सर्वप्राचीनविधिरस्ति। अनेन माध्यमेन परीक्षकः व्यक्तेः व्यवहारस्य मूल्याङ्कनं करोति। तथैव शिक्षकः कक्षामध्ये छात्राणां व्यवहारस्य तथा तेषां चरित्रस्य मूल्याङ्कनं कर्तुं शक्नोति। अयं मूल्याङ्कनविधिः चतुर्विधः भवति, यथा प्रत्यक्ष, परोक्ष, सहभागी तथा असहभागी। ततः परमायाति साक्षात्कारविधिः। अनेन विधिना व्यक्तेः प्रत्यक्ष अवलोकनं कर्तुं शक्यते। अयं विधिः द्विविधः भवति, यथा संरचितः एवं च असंरचितः। यदा साक्षात्कारविधेः समयः तथा प्रश्नानां पूर्वनिर्धारितः भवति तदानीं वयं तत् संरचित साक्षात्कारविधिः इति वक्तुं शक्यते। यदा समयः एवं च प्रश्नः अनिर्धारितः भवति तदानीं तत् असंरचितसाक्षात्कारविधिः इति वक्तुं शक्यते। ततः परमायाति समाजमिति। अनेन विधिना कस्यचित् व्यक्तेः परिचयः समाजे कथं भवति तदुपरि मूल्याङ्कनं कर्तुं शक्यते। अयं तु सोशियोग्राम् इति मूल्याङ्कनस्य उपकरणेन मूल्याङ्कनं कर्तुं शक्यते। इदानीं वयं मूल्याङ्कन उपकरणानां विषये चर्चां कुर्मः। प्रथमतः आयाति प्रश्नावली। कक्षायां यदा शिक्षकः प्रश्नं कुर्वति तदानीं तु प्रश्नावलीमाध्यमेन सः प्रश्नं करोति। प्रश्नावल्याः प्रश्नः क्रमबद्धरूपेण प्रश्नानां तथा विषयाणाम् उपस्थापनं करोति। अयं प्रश्नावलीविधिः तु द्विविधं भवति, यथा प्रतिबन्धितप्रश्नावली एवं च अप्रतिबन्धितप्रश्नावली। यदा प्रश्नावल्याः उत्तराणि आम् न इत्यनेन आयाति तदानीं वयं प्रतिबन्धितप्रश्नावली इति वक्तुं शक्यते। यदा प्रश्नानाम् उत्तराणि विस्तृतरूपेण आयाति तदानीम् अस्माभिः अयं तु अप्रतिबन्धितप्रश्नावली इति वक्तुं शक्यते। ततः परमायाति अनुसूची। गुणमहोदयस्य मतानुसारेण अनुसूची प्रश्नानां प्रयोगात्मकसमूहः भवति, येन शोधकर्ता अथवा शिक्षकः क्रमशः अनुसूच्यौ यथा लिखितं वर्तते तथैव सः प्रश्नं करोति। अयम् अनुसूचिः समयान्तराळे परिवर्तनमपि कर्तुं शक्यते। अयं तु द्विविधं भवति, यथा साक्षात्कार अनुसूची एवं च अवलोकन अनुसूची। ततः परमायाति चिह्नाङ्कनसूची। अयं तु तथ्यानां घटकानां वा उपस्थिति अनुपस्थिति ज्ञातुं प्रयोगः क्रियते। अत्र तथ्यानि आम् न इत्यनेन एवं च रैट् इत्यनेन चिह्नेन सूचितं भवति। अयं तु व्यक्तेः व्यक्तित्वनिर्धारणाय अपि प्रयोगः क्रियते। ततः परमायाति निर्धारणमापनी। अनेन मापन्या परिस्थितीनां, व्यक्तीनां, वस्तूनां तथा संस्थानां गुणानां च निर्धारणं क्रियते।
साधारणतया विशेषतानाम् एवं च गुणानां च निर्णयः निर्धारणमापन्या एव क्रियते। अयं तु निर्धारणमापने 3, 5, 7 बिन्दुना क्रियते, यथा भेरी गुड, गुड, एक्सलेंट एवं प्रकारेण। अयं तु द्विविधं भवति, यथा संख्यामापने एवं च ग्राफ्मापने। ततः परमायाति पोर्ट्फोलियो अथवा प्रपत्रम्। इदं तु छात्राणां कार्यस्य सङ्ग्रहः भवति। अनेन माध्यमेन छात्राणाम् अग्रगतेः तथा उपलब्धिः प्रदर्श्यते। अनेन कस्यचित् व्यक्तिविशेषस्य क्षमतायाः तथा च अधिगमयात्रायां दर्शयितुं प्रयोगः क्रियते। यथा कस्यचित् छात्रः वादविवाद सङ्गीते, कलायां, नृत्ये तथा च निबन्ध, वक्तृता इत्यादिषु सर्वेषु विषयेषु तस्य मूल्याङ्कनं यदा क्रियते तदानीं प्रपत्रस्य प्रयोगेन एव एतेषु सर्वेषु विषयेषु तस्य मूल्याङ्कनं क्रियते। ततः परमायाति आख्यानात्मक अभिलेखः। अयं तु कस्यचित् व्यक्तिविशेषस्य अवलोकितं किमपि विवरणं भवति। अभिलेखेषु विद्यमानाः सूचनाः गुणात्मकं तथा च वर्णनात्मिका भवति। आख्यानात्मक अभिलेखे कस्यचित् व्यक्तिविशेषस्य निर्दिष्टपरिस्थितौ तस्य प्रतिक्रियां सूचयितुं प्रयोगः क्रियते। यथा कस्यचित् बालकः कस्यचित् निर्दिष्टपरिस्थितौ यदि प्रतिक्रियां कृत्वा तुरन्तं क्रोधान्वितः भवति तदानीं तस्य मूल्याकलनम् अनेन विधिना अनेन मूल्याकलन उपकरणेन क्रियते। ततः परमायाति सञ्चय अभिलेखः। सञ्चय अभिलेखेषु विद्यालयेषु छात्राणां विभिन्नानां कार्यक्रमाणाम् एवं च तेषां व्यवहाराणां एकेन निर्दिष्टरूपेण वर्णनात्मकरूपेण व्यवस्थितरूपेण अस्ति। एतेषु छात्राणाम् उपस्थितिः, तेषां शैक्षणिक उपलब्धिः, क्षमता तथा शैक्षणिक अग्रगतिः, सहपाठ्यगामिक्रियासु तेषां सहभागिता, तेषां व्यक्तित्वं, तेषां चरित्रम् इत्यादिषु सर्वेषु विषयेषु तत्र आलेखः प्रस्तुतः भवति। अनेन सञ्चय अभिलेखमाध्यमेन वयं छात्रमध्ये तस्य व्यवहारस्य सम्पूर्णरूपेण मूल्याकलनं कर्तुं शक्यते। एवं प्रकारेण मया मूल्याकलन उपकरणानां विषये प्रस्तुता कृता। नमो नमः।